ॐ हरि ॐ अस्य श्रीगणपति श्रीलक्ष्मीनारायण दत्तात्रेय परब्रह्म परमेश्वर शिव शक्ति श्रीबालकृष्णं पूजनम् यथाशक्ति सुगन्धिद्रव्ये दिव्य अमोघफलदायी स्तोत्रपाठसह अभिषेकम् अहं करिष्ये। ॐ श्रीमन्महागणाधिपतिदेवाय नमः। लक्ष्मी नमो नारायणाय नमः। दत्तात्रेयाय नमोऽस्तु ते। ॐ भूर्भुवः स्वः श्री मन्महागणाधिपति देवाय नमोऽस्तु ते। ॐ सन्नो मित्राः सं वरुणः सन्नो भवतवर्यमा सन्नो इन्द्रो बृहस्पति सन्नो विष्णुरुक्रमः। ॐ गंगा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्रतनया शर्मण्यवती वेदिका क्षिप्रा वेत्रवती महासुरनदी यात्यागया गण्डकी पूर्णा पूर्णजले समुद्रसहितां कुर्यात् सदा मङ्गलम्। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेकेवलं कर्तासि त्वमेकेवलं धर्तासि त्वमेकेवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मा असि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातातव पुरतातौ तरातात अवदक्षिणातातव चोर्ध्वातातव धरातात सर्वतो मां पाहि पाहि समन्तात्
त्वं वाङ्गमय त्वं चिन्मय त्वमानन्दमय त्वं ब्रह्मय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं ततस्ति सति सर्वजगदिदं त्वयि लयिष्यति सर्वजगदिदं त्वयि प्रत्येति त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीत त्वं वस्थात्रयातीत त्वं देत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मक त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं रुद्र त्वमिन्द्र त्वम् अग्नि तं वायु तं सूर्य तं चन्द्रमा त्वं ब्रह्म भूर्भुवः स्वरों गणादीन् पूर्वमुच्चार्य वर्णादि तदनन्तरमनुस्वार परतरम् अर्धेन्दुलासितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यं रूपम् अनुस्वार शान्तिरूपम् बिन्दोरुतररूपं नाद सन्धानं सहिन्ता सन्धिः शैषा गणेशविद्या गणकरोषिः निचुन्दगायत्री छन्दः गणपतिदेवता ॐ गं गणपते नमो नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् ॐ एकदन्तं चतुर्हस्तं पाशं कुशधारिणीं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलेप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आर्विभूतं च सुष्ठयादो प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वर नमो व्रात्पते नमो गणपते नमः ब्रह्मपते नमस्ते तु लम्बोदराय एकदन्ताय लम्बोदराय एकदन्ताय विघ्ननाशिने श्रीसुताय श्रीवरदमूर्तये नमो नमः नमो नमः गजानन नमो नमः गणनायक नमो नमः लंबोदर नमो नमः विघ्नेश्वर नमो नमः गणनायक नमो नमः विनायक नमो नमः रिद्धिसिद्धिदाता नमो नमः श्री गणेशाय नमः श्री महालक्ष्मी नमः ॐ ह्रीं क्लीं श्रीं
ज्ञानिनामपि चेतासि देवी भगवती सा बलादाकोश्य मोहाय महामाया प्रयोज्यति ॐ ह्रीं दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्ते स्मृतामतिमति शुभां ददासि दारिद्र्यदुःखभयहारिणी का त्वदन्या सर्वोपकारकरणाय सदा अर्धचित्ता ॐ ह्रीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते नारायणी नमोऽस्तु ते नारायणी नमोऽस्तु ते नारायणी नमोऽस्तु ते ॐ ह्रीं सर्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यत्राहि नो देवी दुर्गे देवी नमोऽस्तु ते ह्रीं रोगान् शेषान् पहंसि तुष्टारुष्टारुकामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताया धृतां प्रयान्ति ह्रीं शरणागतदीनार्थ परित्राणपरायणे सर्वस्याति हरे देवी नारायणी नमोऽस्तु ते नारायणी नमोऽस्तु ते भगवती नमोऽस्तु ते आद्यशक्ति नमोऽस्तु ते जगदम्बे नमोऽस्तु ते शरणागतदीनार्धपरित्राणपरायणे सर्वस्याति हरे देवी नारायणी नमोऽस्तु ते सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमे त्वया कार्यमस्मद्वेदी विनाशनम् ॐ श्री महालक्ष्मी नमोऽस्तु ते महालक्ष्मी नमोऽस्तु ते महालक्ष्मी नमोऽस्तु ते ॐ विष्णवे नमः ॐ असदे चिन्तयेद्विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं योद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमं नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्नस्वर्गोविन्द सङ्कटे मधुसूदनम् कानने नारसिंह च पावके जलसायिनं जलमध्यवराहं च पर्वते रघुनन्दनं गमने वामन चैव सर्वकार्येषु माधवम्
શ્રી ગુરુદેવ. દત્તાત્રેયાય નમો નમઃ. ભૂત પ્રેત પિશાચાદ્ય યસ્ય સ્મરણમાત્રત દુરાદેવ પલાયન્તે દત્તાત્રેયં નમામિ. तं દત્તાત્રેયં નમામિ. तं દત્તાત્રેયં નમામિ. યન્નામ સ્મરણાદૈન્યં પાપં તાપં ચ નશ્યતિ. ભીતિગ્રહાતિ દુઃસ્વપ્ન દત્તાત્રેયં નમામિ. દત્તાત્રેયં નમામિ. દદ્રુસ્ફોટકકુષ્માકુષ્ઠાદि મહામારી વિશોચિકા નશ્યન્ત્યન્ને અપિ રોગાશ્ચ દત્તાત્રેયં નમામિ. દત્તાત્રેયં નમામિ. સંગજાદિસકાલોત્થા અપિ સાંક્રમિકા ગદા શાસામ્યન્તિ યસ્મરણતો દત્તાત્રેયં નમામિ. દત્તાત્રેયં નમામિ. દત્તાત્રેયં નમામિ. સર્પવૃષિકદ્રષ્ટાનાં વિષાક્તાનાં શરીરેણાં યન્નામ શાન્તિદં શીઘ્રં દત્તાત્રેયં નમામિ. દત્તાત્રેયં નમામિ. ત્રિવિધોતપાત સમનં વિવિધ્યારિસનાશनं યન્નામ ક્રૂરભીતિદં દત્તાત્રેયં નમામિ. દત્તાત્રેયં નમામિ. વૈર્યાદિકૃતમંત્રાદિ પ્રયોગાયશ નશ્યન્તિ દેવાદાશ્ચ દત્તાત્રેયં નમામિ. દત્તાત્રેયં નમામિ. યચ્છિષ્યસ્મરણાસદો ગतं નષ્ટાદિલભ્યતે ય ઈશઃ સર્વતત્રાતા દત્તાત્રેયં નમામિ. तं દત્તાત્રેયં નમામિ. જયલાભયશઃ કામદાતુ દત્તસ્ય યઃ તવં ભોગમોક્ષપ્રદસ્યેમં પઠેદત્ત પ્રિયો ભવેत्. રામ દત્તાત્રેયં નમામિ. ઓમ ભૂર્ભુવઃ શ્રી કૃષ્ણ વાસુદેવ હરિ. વિષ્ણવે નમઃ. ઓમ યસ્ય સ્મરણમાત્રેણ જન્મ સંસારબંધનાત વિમોચતે નમઃ તસ્મૈ વિષ્ણવે પ્રભ વિષ્ણવે. ઓમ નમઃ સમદભૂતાનામાદિભૂભૂતાય ભૂભૂતે અનેકરૂપરૂપાય વિષ્ણવે પ્રભ વિષ્ણવે. ઓમ વિશ્વમવિષ્ણુ ષડકારો ભૂતભવ્ય ભવત્પ્રભુ ભૂતકૃતભૂતભા ભૂતાત્મા ભૂતભાવન ભૂતાત્મા પરમાત્મા ચ મુક્તાનાં પરમાં ગતિ અવ્યય પુરુષ સાક્ષી ક્ષેત્રજ્ઞ અક્ષરે વચમ યોગ યોગ વિદાનેતા વૃધાન પુરુષેશ્વર નારસિંહ પુત્રીમાન કેશવ પુરુષોત્તમ સર્વ સર્વ શિવ થાનુ ભૂતાદિનિધિરવ્યય સંભવો ભાવનો પ્રતા પ્રભવ પ્રભુરીશ્વર સ્વયંભૂ શંભુરાદિત્ય પુષ્કરાક્ષ મહાસ્વન અનાદિની ધનુ દાદા વિધાતા ધાતુ તમ પ્રમેય ઋષિકેશ પદ્મનાભ અમર પ્રભુ. વિશ્વકર્મા મનુ તથા વિરુદ્રમ અગ્રાહ્ય શાશ્વત કૃષ્ણો લોહિતાક્ષ પ્રતર્દન પ્રભુ તત્કૃતામ પવિત્રમ મંગલમ પરમ.
ईशानः प्राणद प्राणो ज्येष्ठः शेष प्रजापति हिरण्यगर्भो भूगर्भो माधव मधुसूदन ईश्वरो विक्रमी धन्वी मेघावि विक्रम क्रम अनुतमो दुरादर्शः कृतज्ञः कुधिरात्मवान् सुरेशः शरणं शर्म विश्वरिता प्रजाभव अहशवशरो व्यालः प्रत्ययः सर्वदर्शनम् अजः सर्वेश्वर सिद्धः सिद्धिः सर्वाधिरच्युत कुशाकविरमेयात्मा सर्वयोगविनिश्रुत वसुर्वशुमना सत्यसमात्मा संहितस्म अमोदः पुण्डरीकाक्षो उषकर्मा उषाकुति रुद्रो बहुचिरा बभ्रु विश्वयोनिषुचि सर्वा अमृतः शाश्वतथाणुवरारोहो महातप सर्वगः सर्वविदभानुविचक्षिणो जनार्दन वेदो वेदविद्व्यङ्ग वेदाङ्ग वेदविद कविः लोकादर्श शूरादर्श धर्मादर्श कुताकुत चतुरात्मा चतुर्व्यूह चतुर्द्रथ चतुर्भुज भ्राजिष्णु भोजनं भूता सहिष्णु जगदादिज अनधो विजयोजिता विश्वयोनि पुनर्वशु उपेन्द्रो वामनः प्रादुर्मोघः शुचिरुचित अतीन्द्रः सङ्ग्रह सर्गोदूतात्मा नियमो यम वेद्यो वेदेशदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महुषाहो महाबल महाबुद्धि महावीर्यो महासति महादुधि अनिदिशवभु त्रिमान् मे यातं महात्रिदुग् महेशाशो महीव्रता श्रीनिवासः सतां गति अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दापतिः मरीचितः मनोहंसः सुवर्णभुजो गौतम हिरण्यनाभः सुतपः पद्मनाभ प्रजापति अमृत्युः सर्वदुःखस्य सन्धाता सन्धिमान् थिर अजो दुर्मर्षण साता विशुद्धात्मा शुरार्या गुरु गुरुतमो धाम सत्यः सत्यपराक्रम निमेषो अनिमेषत्रगिवाचस्पति रुदारधि अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरणम् सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपादावर्तनो निवृतात्मा संवृतः सम्भ्रमर्दन संवर्धको वः निरनिलोधरणिधर सुप्रसाद प्रसन्नात्मा विश्वधु विश्वभु विभु सत्कर्ता सदुज साधुज नारायणो नर असंख्ययो ब्रह्मेयात्मा विशेषः सिद्धकुचुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधन उषायुषभो विष्णुः सपरौषधरम् वर्धनो वर्धमानश्च विविकः त्रुदिशागरम् सुभुजो दुर्धरो वाग्य महेन्द्रो वसुदो वशुनेकरूपो भूहद्रुव श्रीविविष्टप्रकाशन ओजतेजोदुतिधरः प्रकाशात्मा प्रतापन रुद्रः स्फटाक्षरो मन्त्रचन्द्रासु भास्करधुति अमृतासुधभवभानुः ससबिन्दुः सुरेश्वर औषधं जगतः सेतुः सत्यधरः पराक्रम भूतभव्यभवत्नाथः पवनः पावनो नलम् कामः कामभूतकान्तः कामः कामप्रद प्रभुजुगादिको दुगावर्तो निगमायो महासन अदृश्यो अव्यक्तरूपश्च सहस्रजिदनन्दजितम् इष्टो विशिष्टशिष्टिष्ट शिखण्डिनौषौष क्रोधः क्रोधकुतकर्ता विश्वबाहुमैदरम् अच्युतः प्रतित प्राणः प्राणदो वासवानुज अपानीतिरधिष्ठानं रमत प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यवरदो वायुवान् वासुदेवो बुहदभानुरादिदेव पुरन्दर अशोकतारणतारः सुरः सौरिजनेश्वर अनुकूलः सदावर्त पद्मी पद्मनिभीषण पद्मनाभोरिन्द्राक्ष पद्मगर्भशरीरभूत् महर्षिरुदो वृदातमः गरुडध्वज अतुलः सर्वो भीमः समयज्ञो हविहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समिति जय वीक्षरो रोहितो मार्गो हेतु दामोदर सह महीधरो महाभाग वेगवान् मितासन उद्भवः भ्रुवणो दिवः श्रीगरो परमेश्वर कारणं कर्ता विकर्ता गहनुगो व्यवसायो व्यवधान संतान ध्रुवः परदेहि परमः स्पष्ट तुष्ट पुरुषवेषणम् रामो वीरजो मार्गो नेयो नयो अनय वीरः सतिमता श्रेष्ठो धर्मोदरविद्युतं वैकुण्ठः पुरुष प्राणः प्राणदः प्रणवधु हिरण्यगर्भ शत्रुनो यादवायुरदोषजरुदुः सुदर्शनकालः परमेति परिग्रह उग्रह शमशरो दश विश्राम विश्वदक्षिणम् विस्तारः तावरथाणु प्रमाण विजव्यम् अर्धोऽनर्थ महाकोश महाभोग महाधन अर्णिविनथ विश्वभूर्धमयुगो महामग नक्षत्र नेमि नक्षत्रीक्षमः क्षाम शमिहनम् यज्ञ क्रतुः सत्रं शताङ्गतिः शरोदसी मुक्तात्मा शरोद ज्ञानमुत्तमम् सुरतः सुमुख सुद्म सुदोषः सुखदः सुहद मनोहरोजितक्रोधो वीरबाहु विदारण स्वापन स्वव्यापिनी कर्मणिक कर्मकुदव सर्ववत्सलवशिरत्नगर्भुधनेश्वर धर्मकुधर्मी सदा सदाक्षरमक्षरमज्ञाता सत्रासु विदातकृतलक्षणम्
भवति नेमिः सत्त्वसत्त्वसिंहभूतमहेश्वर आदिदेवो महादेवो देवेषु देवभूतगुरुः उत्तरो गोपति गोता ज्ञानगम्य पुरातनम् शरीरभूतभूतभूता कवीन्द्रपुरी दक्षिण सोमपो अमृतपः सोमः पुरुजितपुरुषतम् विनयो जयः सत्य संगोदासा साधुदाम्पतिः जीवो विनीता साक्षी मुकुन्दोमित विक्रममुनिधिरनन्ततमोदधिशकन्तकम् अजो माहारः सभायोजिता मित्रप्रमोदन आनन्दो नन्दनो नन्दः शतधर्मात्रिक्रमः श्रीकपिलाचार्य कुतकिमेदिनीपतिः श्रीपदतीर्थसाध्यक्ष महासुखगुणातुद महावराहो गोविन्द सुरेण कनकागति भुजो गभीरो गणुचक्रगदाधर वेद्या स्वांगो अजित कृष्णो दृढ संकर्षण अच्युत वरुणो वारुणो मुक्षपुष्कराक्षमामन भगवान भगाहन जीवन माली हलाविदादित्य ज्योतिरादित्य सैनुगति शतम सुधन वाखंडपर सुधारुण द्रविण प्रद दिवि स्मुख समुद्रव्यास वाचस्पतिरयुनिज श्री श्याम सामग साम निर्वाण भेषजं विशग संन्यासुकर्म साधुनिज साधिः परायणम् सुभङ्गः शान्तिद्रस्रष्टा कुमुदः कुवलेशय गोहितो गोपति गोताउषपाक्षोषप्रिय अनिवर्तिनिवृतात्मा संक्षिप्ता क्षेमगुचिव त्रिवसवक्षाः त्रिवास त्रिपति श्रीमतावरम् त्रिदः त्रिशः त्रिनिवासः त्रिनिधि त्रिभवन श्रीधर श्रीकर श्रेय श्रीमालुत्रयात्रय स्वक्षस्वङ्गसतानन्दो नदी ज्योतिर्गणेश्वर विजितात्मा विजयात्मा सत्कीर्ति चिन्ह संशय उदीर्णः सर्वतः चक्षुरनिश शाश्वतधिरभूषजभूषण भूतिविशोकशोकनाथनम् अर्चिस्मानचित्तकुम्भैषुधात्मैषुधनम् अनिरुद्धो अव्रतिरथ प्रद्युम्नमित विक्रम कालनिमिनिहावीरः सौरीसुरजनेश्वर त्रिलोकात्मा त्रिलोकेशः केशवः केशयः हरि कामदेव कामपाल कामी कान्तः कुतागम निदेश बापु विष्णु वीरो नन्दो धनञ्जय ब्रह्मण्य ब्रह्मबुध ब्रह्मा ब्रह्म ब्रह्मयोर्धन ब्रह्मयुध ब्राह्मण ब्रह्मी ब्रह्मज्ञ ब्राह्मण प्रिय महाक्रमो महाक्रम महातेजा महोरग महाक्रतु महायुज महायज्ञ महाविः तव्यः तव प्रियदुतं स्तोत्रं तुतितुतारणप्रिय पूर्णः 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 पूरिता पुण्य पुण्यगिरिरनामय मनोजवर्धितं करो वसुरिता वसुप्रद वसुप्रद वासुदेव शुरुष्मनाहवि सदगतिः सदगुति सदगतिः सदगुति सत्ता सदगुति सत्परायण सूरसेनो यदुशेष सन्निवास सुयामुन भूतावास वासुदेव सर्वासु नीलयोन अल भूतावास वासुदेव सर्वासु नीलयो अनल दर्पः दर्पदुदुदुधरोधा पराजितम् विश्वमूर्ति महामूर्ति जितमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यत शतमूर्तिशताननम् एकोनेकशवकः किं यतत्पदमनुतमं लोकबन्धु लोकनाथो माधवपतवशलशुवर्णवर्णयिमाङ्गवराङ्गचन्दनागदिविरः विषमशून्यो शून्यो दूतासीरचल अचल अमानिमानमान्यो लोकस्वामी त्रिलोकदुःखम् सुमेधामेतद्योतन्यशते मेघाधराधर तेजो उदोदुतिधर सर्वसद्रं भूतावर प्रग्रहो निग्रहो व्यग्रो निगशो गदाग्रज चतुर्मुखी चतुर्भाव चतुर्यो चतुर्गति चतुरात्मा चतुर्भाव चतुर्वेद विजय कपा समावर्तो निवृतात्मा दुर्जयो दुरतिक्रम दुर्लभो दुर्गम दुर्गो दुरावासो दुरार्या शुभांगो लोकसारंगः सुतन्तु तन्तुवर्धनम् इंद्रकर्मा महाकर्मा कुतकर्मा कुतागमुद्भवः सुन्दर सुन्दरत्ननाभः सुलोचनम् सुलोचन अर्कोवाजसन शृङ्गी जयन्तः सरयुजय सुवर्णबिन्दुरक्षोभ्यः शर्वागीश्वरेश्वर महारथो महाकृतो महाभूतो महानिधिः भूमुदः कुन्दरकुन्दव्रजन्य भावनो निलम् अमृतासु अमृतबाबु सर्वज्ञशरदमुखशूलभः सुव्रतः सिद्धः सद्भुजिजदूताभरण्य क्रोधो दुम्बरो सुतचाणुराद्रणिसुदनम् सहस्राजिशतजीव सप्तदासतवानमुदिरनद्यु अचिन्त्यभयकुलभयनाथन अणुबुहत्तु स स्थूलगुणपुनिगुणमान् अद्भुत स्वदूत श्वास प्रागंसवर्धन भारभूत कथितो योगी योगीश सर्वकामद आश्रमः त्रमणक्षाम सुवर्णवायुवाहनम् धनुर्धरो धनुर्वेदो धनुर्धमयितादमः अपराजितः सर्वशः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सतधर्मपरायणम् अभिप्राय प्रियारोरप्रियकृतप्रीतिवर्धन विहायशक्तिज्योतिः सुरुचिहुतभुविभुरविविरोचन सूर्य सविता रविलोचनम्
अनंत उदभुगभूता सुगधोनिकजोग्रज अर्णिविन शदाम छिलोकाधिष्ठानं मदभूत सनात सनातनतम कपिलः कपिरव्यय स्वतिदः स्वतिगु स्वति स्वतिभुग स्वति दक्षिण रुद्र कुण्डली चक्री विक्रमिचित शासन शताधिक सदस शिशिर सर्वरिकरम् अक्रूरपेशलो दक्षु दक्षिणाक्षमिनावर विद्वतम विदभय पुण्यश्रवण कीर्तनम् उत्तारण दुष्कृतिहा पुण्य दुष्कृतनाथन वीरारक्षण संतो जीवन परिदत पर्यवतित अनंत रूप अनंत श्री जित मुनिभयाव चतुरतो कबीरात्मा विदेशो व्याधिषु दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिरांगद जननो जन जन्मादि भीमो भीम पराक्रम आधार निलयोधाता बुद्वहाद प्रजागर ऊर्ध्वग सत्पदाचार प्राणदः प्राणापण प्रमाण प्राण निलय प्राणभूत प्राण जीवन तत तत विदेकात्मजं मुदुजराधिक भूर्भुर्व स्वतरुतार सविता प्रपितामह यज्ञो यज्ञपति यज्वा यज्ञामो यज्ञवाहन यज्ञभूत यज्ञकुत यज्ञ यज्ञभुज यज्ञ साधन यज्ञान्तकुत यज्ञ गुजमन्मनादिवच आत्मयोनिः स्वयं जातो एकान सामगायन देवकी नंदन स्रष्टाक्षितिश पावनादन संगपुनन्दकी चक्रिसारन्दन वागदाधर रथांगपाणिरक्षोभ्य सर्वप्रणायुध ॐ नमः इति नमो दुरन्ताय शत्रमूर्ते शत्रपादाय शत्रुवाय शत्रणानि पुरुषाय शाश्वते शत्रकुटिकुधारिणे नमो नमः ॐ नमो वसनताय शत्रमूर्ते शत्रपादाक्षि शुरुभाय शत्रणानि पुरुषाय शाश्वते शत्रकुटिकुधारणे नमोऽस्तु ते पुरुषोत्तम योग श्री भगवान वाच ऊर्ध्वा ऊर्ध्वा मूलमादः साखम् अस्वसं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यतं वेद स वेदवित् अधश्चोर्ध्वप्रसृष्टादस्य शाखा गुणप्रभूता विषयप्रवालम् अधश्च मूलाननुसततानि कर्मानुबन्धिनी मनुष्यलोके न रूपं शेतथोपलभ्यते नान्तो न चार्दिन च सम्प्रतिष्ठा अस्वस्थमेनं सुविरूढमूलं शमसत्रेन्द्रेण चित्वा ततपदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चार्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः पृष्ठा पुराणी निर्माणमोहाजितशङ्खदोषाध्यात्मनित्या विनियुक्तकामा द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्ति मूढापदं यं तथा न तदभासयते सूर्यो न शताङ्को न पावक यदगत्वा न निवर्तन्ते तद्धाम परमं मम ममेवासु जीवलोके जीवभूतसनातन मनसष्टानीन्द्रियाणि प्रवृत्तानि कर्षति शरीरं यदवाप्नोति यच्चाप्नुक्रामतीश्वर गृहीत्वतानि संयाति वायुगणानि वा स्यादक्षोत्रं च सुस्वसनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते भूतक्रामन्तं चितं वापि भूजानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुष यतन्तो योगिनश्चैनं पश्यन्त्यात्मनोचितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्तचेतश यदादित्यगतं तेजो जगदभासयते अखिलं यच्चन्द्रमसि यज्ञाग्नो तत्तेजो विधि मामकं गामाविश्य च भूतानि धारयाम्यमो मोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा ऋषात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः
प्राणापानसमायुक्तपचामनं चतुर्विधं सर्वशचाहमृति सन्निविष्टो मत्तः स्मोति ज्ञानमोहनं च वेदेश्च सर्वैरहमेव वेद्यो वेदान्तकुद्वेदवेदेव चाहं द्वाविमो पुरुषो लोके क्षरश्चाक्षरेव च क्षर सर्वाणि भूतानि कूटत्वक्षरोच्यते उत्तमः पुरुषत्वन्यपरमात्मदायत यो लोकत्रयमाविश्य बिभर्त्यव्ययेश्वर यस्माक्षरमतीतो अहमक्षरादवियुतम् अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमम् यो मामेव सम्मूढो जानाति पुरुषोत्तमम् स सर्वविद भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तमया नद एतद्बुद्ध्वा बुद्धिमान् स्यात् कुतकुत्यश्च भारत पुरुषोत्तम यो सम्पूर्णम् भवसर्वदृशादीप्ताभिनो सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्या महाकालमोकारमल्लेश्वरम् करल्यां जनाथं च दाक्षिण्यामीं शङ्करं सेतुवन्दे दुरामेशं नागेशं दारुकावने वाराणस्याधु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं तु सुनीशं शिवालये एतानि ज्योतिर्लिङ्गानि प्रातःसायं पठे नर तद्जन्मकृतं पापं स्मरणेन विनश्यति। ॐ जपाकुसुम शङ्कासेव्य महादुतिं तपोनिधरपापद्मं प्रणतोऽस्मि दिवाकरम् दधिसंदुसारावं शिरोदार्णवसम्भवं नमामि सचिनं सोमं शम्भुमुकुटभूषणं धरणीगर्भसम्भूतविद्युतकान्तिसमप्रभं कुमारं सविहतं तं मङ्गलं प्रणमाम्यम्। ॐ प्रियङ्कुकलिकाश्यामं रूपेणावृतिमं बुधं सौम्यं सौम्यगुणपेतं तं बुधं प्रणमाम्यम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिविदं त्रिलोकेशं तं नमामि बृहस्पतिं हेमकुन्दमुनालाभं नित्यानां परमं गुरुं सर्वशास्त्रोक्तारं भार्गवं प्रणमाम्यम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामाजं सम्भुतं तं नमामि शनैश्वरं वर्धकार्यमहावीरचन्द्रादित्यमृतं सिंहिकागर्भशम्भुतं तं रामं प्रणमाम्यं फलासुसङ्काशं तारकाग्रमतकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यम्। ॐ हर हर महादेव। परब्रह्म परम पिता परमात्मा परमेश्वर नमोस्तुते। इति श्रीगणपति श्रीलक्ष्मीनारायण दत्तात्रेय शिव शालिग्राम पूजनं श्रीकृष्णार्पणमस्तु। ॐ गणानां त्वां गणपतिगुं हवामहे निदिन्नां त्वां निधिपतिगुं हवामहे प्रियाणां त्वां प्रियपतिगुं हवामहे वसो मम आहमजानि गर्भधमात्मजासि गर्भधम्। ॐ गणानां त्वां गणपतिगुं हवामहे प्रियाणां त्वां प्रियपतिगुं हवामहे निदिन्नां त्वां निधिपतिगुं हवामहे वसौ मम आहमजानि गर्भधमात्मजासि गर्भधम्। ॐ गणानां त्वां गणपतिगुं हवामहे प्रियाणां त्वां प्रियपतिगुं हवामहे निदिन्नां त्वां निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमात्मजासि गर्भधम्। ॐ भूर्भुवः स्वः ॐ तत्सवितुर्वरेण्यं भर्गोदेवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गोदेवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गोदेवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं
देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य